ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। ॐ विनायकाय नमः। ॐ गणाध्यक्षाय नमः। ॐ बालचन्द्राय नमः। ॐ गजाननाय नमः। ॐ शूर्पकर्णाय नमः। ॐ एरम्बाय नमः। ॐ स्कन्दपूर्वजाय नमः। ॐ श्री गुरुविनायकस्वामिने नमः। ॐ बालकुबेरगणपतये नमः। ॐ वरसिद्धिविनायकस्वामिने नमः। ॐ सेल्वविनायकस्वामिने नमः। ॐ கற்பகவிநாயகஸ்வாமி. ஓம் ஸ்ரீ சத்யநாராயணனே போற்றி. ஓம் ஸ்ரீ சத்யநாராயணனே போற்றி. ஓம் ஸ்ரீ சந்தான கோபாலனே போற்றி. ஓம் ஸ்ரீ சந்தான கோபாலனே போற்றி. ஓம் ஸ்ரீ கோவிந்தனே போற்றி. ஓம் ஸ்ரீ கோவிந்தனே போற்றி. ஓம் ஸ்ரீ கிருஷ்ணா போற்றி. ஓம் ஸ்ரீ கிருஷ்ணா போற்றி. ஓம் ஸ்ரீ ராமா போற்றி. ஓம் ஸ்ரீ ராமா போற்றி. ஓம் ஸ்ரீ லக்ஷ்மி நரசிம்மனே போற்றி. ஓம் ஸ்ரீ லக்ஷ்மி நரசிம்மனே போற்றி. ஓம் ஸ்ரீ அயக்ரீவா போற்றி. ஓம் ஸ்ரீ அயக்ரீவா போற்றி. ஓம் ஸ்ரீ சுதர்சனா போற்றி. ஓம் ஸ்ரீ சுதர்சனா போற்றி. ஓம் ஸ்ரீ தன்வந்திரியே போற்றி. ஓம் ஸ்ரீ தன்வந்திரியே போற்றி. ஓம் ஸ்ரீ லக்ஷ்மி நாராயணா போற்றி. ஓம் ஸ்ரீ லக்ஷ்மி நாராயணா போற்றி. ஓம் ஸ்ரீ ஆஞ்சநேயா போற்றி. ஓம் ஸ்ரீ ஆஞ்சநேயா போற்றி. ஓம் ஸ்ரீ ஆதித்ய பிரபுவே போற்றி. ஓம் சூரியனே போற்றி. ஓம் ஸ்ரீ சூரியனே போற்றி. ஓம் ஸ்ரீ அங்காரகனே போற்றி. ஓம் ஸ்ரீ அங்காரகனே போற்றி. ஓம் ஸ்ரீ புதனே போற்றி. ஓம் ஸ்ரீ புதனே போற்றி. ஓம் ஸ்ரீ குரு பகவானே போற்றி. ஓம் ஸ்ரீ குரு பகவானே போற்றி. ஓம் ஸ்ரீ சுக்கிரனே போற்றி. ஓம் ஸ்ரீ சுக்கிரனே போற்றி. ஓம் ஸ்ரீ சனீஸ்வரனே போற்றி. ஓம் ஸ்ரீ சனீஸ்வரனே போற்றி. ஓம் ஸ்ரீ ராகுவே போற்றி. ஓம் ஸ்ரீ ராகுவே போற்றி. ஓம் ஸ்ரீ கேதுவே போற்றி. ஓம் ஸ்ரீ கேதுவே போற்றி. ஓம் ஸ்ரீ நாரதா போற்றி. ஓம் ஸ்ரீ நாரதா போற்றி. ஓம் ஸ்ரீ இந்திரனே போற்றி. ஓம் ஸ்ரீ இந்திரனே போற்றி. ஓம் ஸ்ரீ வருணனே போற்றி. ஓம் ஸ்ரீ வருணனே போற்றி. ஓம் ஸ்ரீ வாயுவே போற்றி. ஓம் ஸ்ரீ வாயுவே போற்றி. ஓம் ஸ்ரீ அக்னியே போற்றி. ஓம் ஸ்ரீ அக்னியே போற்றி. ஓம் ஸ்ரீ குபேரா போற்றி. ஓம் ஸ்ரீ குபே त्वया दुष्टश्चित्रमिन्धते वसुसानो दुषस्व द्रविणोन्नमेधे मेधान्मयिन्द्रो ददातु मेधां देवी सरस्वती मेधान्मे अश्विना उभावा दत्तां पुष्करस्रजा अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवीं मेधा सरस्वती सा मां मेधा सुरभिर्दुषता गुं स्वाहा। लक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते आद्यन्तरगिते देवी आदिशक्तिमगेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्ममगारौत्रे मगाशक्तिमगोदरे मगापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्मी अष्टकं स्तोत्रं यत् पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वथा एककाले पठे नित्यं महापहं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं धरणी गर्भसम्भूतं विद्युद्गान्धिसमप्रभं कुमारं शक्तिगस्तं तं मङ्गलं प्रणमाम्यगं प्रियङ्गुगलिकाश्यामं रूपेण प्रतिमम्बुतं सौम्यं सौम्यं गुणोभेतं तं भूतं प्रणमाम्यगं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यगं। नीलाजनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं मगावि ग्लौं ऐं नमो भगवते वार्ताळि वार्ताळे वारागि वारागे वरागमुगि वरागमुगे अन्धे अन्धिनि नमः। रुन्धे रुन्धिनि नमः। जम्बे जम्भिनि नमः। मोगे मोगिनि नमः। स्तम्भे स्तम्भिनि नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्श्चित्त चक्षुर्मुख कतिजिह्वा स्तम्पनं गुरु गुरु शीघ्रं वश्यं ऐं क्लौं ऐं टह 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 हुं अस्त्राय पट्। श्रीवारागी अम्बिकायै नमः। महिषध्वजाय विद्महे दण्डहस्ताय धीमहि तन्नो वारागी प्रचोदयात्। स्वाहा गणपति गुम्मवामगे कविं कवीनामुपवश्रवस्तमं ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सीदसाधनम्। ॐ श्री महागणपतये नमः। पूर्णाहुतिम् उत्तमां जुघोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति। अत इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। पूर्णमत पूर्णमिदं पूर्णमुदच्यते पूर्णमेव अविष्यते। स्वाहा। समर्पयामि। श्री गुरुभ्यो नमः। हरिः ओम्। ॐ आपताम् अपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यगम्। आर्तानामार्तिगन्तारं भीतानां भीतिनाशनं विशदां कालदण्डन्तं रामचन्द्रं नमाम्यगम्। नमः कोदण्डहस्ताय सन्धिकृतसराय च खण्डिताखिलदैत्याय रामाय पन्निवारिणे रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः। अग्रध पृष्ठदश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ। सन्नद कवची कट्खी चापपानतरो युवा गज्जन्मदूतलक्ष्मणः। अच्युतानन्द गोविन्द अच्युतानन्द गोविन्द नामोच्चारण भेषजात् नश्यन्ति सकलारोगा। सत्यं सत्यं वदाम्यघं सत्यं सत्यं पुनः सत्यम् उद्धृत पुदमुच्यते। वेदाशास्त्रं परं नास्ति न चैवं केशवात् परं। शरीरे जर्जरीभूते व्याधिक्रेते खले परे औषधं जानवीतो ये वैद्यो नारायणो हरिः। आलोट्य सर्वशास्त्राणि विसार्क्या च पुनः पुनः इदमेकं सुनिष्पन्तं ध्येयो नारायणो हरिः। ॐ दशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो श्रीराम प्रचोदयात्। हरे राम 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 हरे। पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पो पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। राजाधिराजाय प्रसज्ञ सागिने नमो वयं वै श्रवणाय कुर्महे। समे कामां कामकामायमक्यो कामेश्वरो वै श्रवणो ददाधो। कुबेराय वैश्रवणाय மகாராஜாய நம. உலகளந்த உத்தமன் பெயர் பாடி நாங்கள்லம் பாவைக்கு சாற்று நீராடினாய். தீங்கில்லி நாளெல்லாம் திங்கள் மும்மாரி பெய்து ஓங்கு பெரும் சென்னல் ஓடு கயலுகள பூங்குவளை போலே பொறிவண்டு கண்கடுப்ப தேங்காதே புக்கிருந்து சீற்றம் முறைப்பட்டு வாங்க குரல் நினைக்கும் வள்ளல் பெரும் பசுக்கள் நீங்காத செல்வம் நிறைந்தோ. அக்ஷத போடுங்கோ. பூஜ்யாய ராகவேந்திராய சத்யதர்மரதாய ச பஜதாம் கல்பவ்ருக்ஷாய நமதாம் காமதேனுவே. கை நிறைய அள்ளி அக்னியில் நடுவில் போடணும். சரியா? ஆரம்பிக்கலாமா? மஞ்சள் எடுத்துட்டியா? கொஞ்சம் கொஞ்சமா உருண்டை உருண்டையா போட்டுட்டே வா. ஓம் இந்திர உவாச்ச நமஸ்தேஸ்து மகாமாயே ஸ்ரீபீட்டே சுரபூஜிதே சங்கு சக்கரகதாஹஸ்தே மகாலக்ஷ்மி நமோஸ்துதே. நமஸ்தே கருடாரூடே சோலாசுரபயங்கரி சர்வ பாபஹரே தேவி மகாலக்ஷ்மி நமோஸ்துதே. சர்வஜ்ஞே சர்வவரதே சர்வதுஷ்டபயங்கரி சர்வதுக்கஹரே தேவி மகாலக்ஷ்மி நமோஸ்து.